शिरः सर्वं स्वर्गात् पशुपतिशिरस्तः क्षितिधरं महिग्रादुत्तुङ्गात् अवनिमवनेश्चापि जलधिम् अधोधो गङ्गेयं पदमुपगतास्तोकमथवा विवेकभ्रष्टानां भवति विनिपातः शतमुखः विवेकभ्रष्टानां भवति विनिपातः शतमुखः। इयं गङ्गा स्वर्गात् सार्वं शिरः पतति, तदनु पशुपतिशिरस्तः इयं गङ्गा क्षितिधरं हिमालयं प्राप्नोति, उत्तुङ्गात् महिग्रहात् हिमालयात् अवनिम् अपि च सा प्राप्ता, ततः अवनेः अपि यथाक्रमं जलधिं समुद्रं सा प्राप्तवती। अनेन प्रकारेण इयं गङ्गा अधो अधः अर्थात् यथाक्रमम् अधः अधः स्तोकं पदम् उपगता। अत एव कथितं विवेकभ्रष्टानां भवति विनिपातः शतमुखः। इत्थम् अत्र उदाहरणार्थम् एव प्रतिपादितम्। अन्यथा गङ्गा तु अस्माकं माता वर्तते, तथापि अत्र भर्तृहरिणा इत्थं प्रतिपादितमस्ति। सदा सर्वदा विवेकत्वं भवतु। अस्तु, नमो नमः।